श्रीगणेशाय नमः। महादेवीं महाशक्तिं भवानीं भववल्लभं भवदीपञ्चनागरीं वन्दे त्वं लोकमातरं। भक्तप्रियं भक्तिकाम्यं भक्तनं कीर्तिवर्धिकं भवप्रियं सतीं देवीं वन्दे त्वं भक्तावतवत्सलम्। अन्नपूर्णसतारापूर्ण पर्वतीं पर्वपूजितां महेचवरीं वृषरुतं वन्दे त्वं परमेचवरीं। कलारात्रिमहारात्रिं मोहरात्रिं जनेचवरीं शिवाकानन्दं शम्भुशक्तिं वन्दे द्वामजननीं मम। जगदाश्रीमजगदान्त्रीं जगत्संहारकारिणीं मुनिभिः संस्तुधाम भद्रं वन्दे द्वाममोक्षदायनीं। देवादुःखरमम्बं सदा देवसहयागम मुनिदेवै सदा सेव्यं वन्दे त्वं देवपूजितं। त्रिनेत्रं सङ्घरीं गौरीं भोगामोक्षप्रदं शिवं महामयं जगतबीजं वन्दे त्वं जगत्वरीं। शरणागतजीवनं सर्वतकविनाशिनीं सुगासम्पादकरं नित्यं वन्दे त्वं प्रकृतिं ब्रह्म।